योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, भगवन्तः रसराजप्रभवः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं वैशाखमासे कृष्णपक्षे षष्ठ्यां सोमवासरे एतदनुसारं मयिमासस्य 19 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवद्विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं स्वजीवनं मङ्गलं कर्तुं वयं मिलित्वा मङ्गलां यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः भ्रान्तिनिवारणाय भ्रमनिवारणाय स्वाध्यासापनयं कुरु इति ध्रुववाक्येन अस्मान् प्रेरयन्ति, कथयन्ति च। प्रारब्धं पुष्यति वपुरिति निश्चित्य निश्चलः धैर्यमालम्ब्य यत्नेन स्वाध्यासापनयं कुरु। मनुष्यस्य जीवने यदा सर्वाः अपि चिन्ताः पूर्णाः भवन्ति तस्मिन् समये केवलम् एकस्य शरीरस्य चिन्तायै मनुष्यः प्रवृत्तः भवति इति स्वाभाविकमस्ति। आत्मनस्तु कामाय सर्वं प्रियं भवति इति उपनिषद्वचनं वर्तते। बाह्यजगतः एकापि चिन्ता यदा मनुष्यस्य जीवने न भवति तस्मिन् समये केवलं शरीरस्य एका चिन्ता भवति, यद् मम एतस्य शरीरस्य किं भविष्यति, मम शरीरस्य लालनाय पालनाय पोषणाय संरक्षणाय के उपायाः सन्ति। अतः एव भगवत्पादैः उक्तं यत् शरीरस्य चिन्ता प्रारब्धे स्थापनीया। प्रारब्धं पुष्यति वपुः।
भाग्येन अस्माभिः देहः सम्प्राप्तः वर्तते। पूर्वजन्मनः वासनायाः कारणेन अस्माभिः देहः सम्प्राप्तः वर्तते। पूर्वजन्मनः कर्मणां फलं प्राप्तं यदस्माभिः शरीरं प्राप्तम्। अतः पूर्वजन्म कृतं कर्म तद्देवमिति कथ्यते। पूर्वजन्मनि अस्माकं यत् कर्म आसीत् तत् कर्म एव भाग्यं भूत्वा एतस्मिन् जन्मनि अस्माभिः सह भवति, अस्माभिः सह तिष्ठति। अतः अत्र प्रोक्तं प्रारब्धं पुष्यति वपुः। किन्तु यदि मनुष्यः एकवारम् एकापि चिंता नास्ति किन्तु केवलं शरीरस्य चिन्तायां जीवनं यापयति, पश्चात् पुनः उत्तरोत्तरं चिन्ता वृद्धिर्भवति। आदौ शरीरस्य चिन्ता भवति, पश्चात् वस्त्राणां, पश्चात् भोजनस्य, पश्चात् गृहस्य, पश्चात् वैभवस्य, एवं प्रकारेण चिन्ता वृद्धिः भवति। किन्तु चिन्तायाः मूलमस्ति शरीरम्। यदि मनुष्यः सावधानः न भवति, शरीरस्य चिन्तां न त्यजति चेत् पुनः धैर्यस्य अभावेन तस्य अग्रिमा यात्रा भवति। किन्तु पृथिव्यां यदि सर्वाधिकं प्रियं किमपि अस्ति चेत् मनुष्यस्य यत् शरीरमस्ति तत् शरीरं तस्मै रोचते इति कृत्वा उपनिषदि तथा उक्तं यद् आत्मनस्तु कामाय सर्वं प्रियं भवति। अत्र आत्मनस्तु कामाय नाम स्वजीवनस्य कामाय सर्वं प्रियं भवति। सर्वाधिकं प्रियं वर्तते शरीरं, स्वशरीरम्। अस्माकं प्रीतिः भवति अस्माकं शरीरे। तर्हि अत्र भगवत्पादाः कथयन्ति यदि शरीरविषयिणी चिंता नास्ति चेत् तव विजयः, किन्तु यदि सा एका चिंता अस्ति चेत् शनैः शनैः पुनः चिन्तायाम् अभिवृद्धिर्भविष्यति। तत्फलस्वरूपेण मनसि विक्षेपाः समागमिष्यन्ति, एवं च तैः विक्षेपैः अस्माभिः या साधना कृता वर्तते सा साधना नष्टा भविष्यति। शरीरं रोगमन्दिरम् इति उक्तं। शरीराय शास्त्रेषु बहु प्रोक्तं वर्तते। यत् शरीरं रोगमन्दिरमपि अस्ति, देहो देवालयः प्रोक्तः इति वाक्येन अस्माकं देहः एव देवालयः अस्ति। कया दृष्ट्या अस्माभिः शरीरस्य संरक्षणं क्रियते, शरीरं प्रति अस्माकं का दृष्टिः वर्तते, तस्य उपरि आधारः वर्तते अग्रिमयात्रायाः। यदि मनसि विक्षेपाः भवन्ति चेत् तेन कारणेन अस्माकं साधना नष्टा भवति। एवं च यदा मनुष्यस्य एकवारं साधना नष्टा भवति पश्चात् तु निश्चितमेव अस्ति यत् तस्य अधःपतनं वर्तते। तर्हि मनुष्यस्य यद् अधःपतनमस्ति तस्य मूलं कारणमस्ति देहासक्तिः, शरीरासक्तिः। तद् यावत् कालं वर्तते तावत् कालपर्यन्तं सः साधनां कर्तुं प्रवृत्तः न भवति। साधना अपि एका साधना अस्ति, उपासना अपि एका उपासना अस्ति। यदि मनुष्यः निष्ठया उपासनां करोति चेत् तया उपासनया तस्य ऊर्ध्वगतिः भवति, तया साधनया तस्य ऊर्ध्वगतिर्भवति। किन्तु शरीरासक्तिः भवति, मनसि विक्षेपाः सन्ति इति कृत्वा पुनः तस्य साधनानाशः, साधनायाः नाशेन अधःपतनेन पुनः नूतनं शरीरम्। एवं प्रकारेण पुनः इयं यात्रा चलति। पुनरपि जननं पुनरपि मरणम् इति तेन कारणेन भवति। अतः अस्माभिः सावधानेन भाव्यमत्र इति भगवत्पादानां वचनं। तर्हि शरीरस्य मूलं कारणमस्ति प्रारब्धं। कथनस्य इदं तात्पर्यम्। 84,00,000 योनयः सन्ति, तासां सर्वासां योनिनां तेषां सर्वेषां शरीराणां यदि मूलं कारणं किमपि अस्ति चेदस्ति प्रारब्धं, भाग्यं, दिष्टि।
दैवम् एतद् मूलं कारणं। भाग्यस्य कारणमस्ति कर्म। अतः भगवत्पादाः यस्मिन् विषये कथयन्ति तस्मिन् विषये एव भगवान् श्रीकृष्णः भगवद्गीतायां कथयति। कर्मणा जायते जन्तुः कर्मणैव प्रलीयते। अर्थात कथनस्य इदं तात्पर्यं यदि कर्म क्रियते शनैः शनैः अस्माभिः कर्माणि समापनीयानि सन्ति, अतः भगवान् भगवद्गीतायां निगदति। कथनस्य इदं मूलं वाक्यमस्ति यदिदानीमहं वदामि। तर्हि सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। कर्मणः यात्रा यदा ज्ञाने परिसमाप्ता भवति तेन एकः लाभः वर्तते यत् कर्माणि पूर्णानि अर्थात् प्रारब्धनाशः। प्रारब्धनाशः अर्थात् पुनः शरीरस्य अप्राप्तिः। अस्माकं अध्यात्मपरम्परायां संस्कृतवाङ्मये त्रिविधं कर्म प्रोक्तं वर्तते। तत्र एकं कर्म अस्ति क्रियमाणकर्म, द्वितीयं कर्म अस्ति सञ्चितकर्म, तृतीयं कर्म अस्ति प्रारब्धं कर्म वा प्रारब्धकर्म। त्रयाणामपि नाशः भवति चेत् त्रयाणामपि शरीराणां नाशः भवति। स्थूलदेहस्य नाशः भवति, अस्माभिः विचार्यते मोक्षः सम्प्राप्तः, किन्तु सूक्ष्मशरीरं तु तथैव भवति। सूक्ष्मशरीरस्य नाशः अस्माभिः कल्पितः, अस्माभिः विचार्यते मम पुनः आगमनं न भविष्यति, किन्तु तृतीयं कारणशरीरमस्ति, तस्य कारणशरीरस्यापि नाशः भवति चेत् पुनरागमनं नास्ति, अर्थात् प्रारब्धनाशः। अतः भगवान् कथयति यत् श्रेयो हि ज्ञानम् अभ्यासात्, ज्ञानात् ध्यानं विशिष्यते, ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम्। अत्र अस्माकं श्रेयः कुत्र अस्ति? तर्हि श्रेयः अस्ति अस्माकं ज्ञाने, न तु कर्मणि। ज्ञानं कुतः आगच्छति? अभ्यासात्। श्रेयो हि ज्ञानम् अभ्यासात्। अभ्यासेन ज्ञानलाभः वा ज्ञानप्राप्तिर्भवति। तस्य फलश्रुतिः का? तर्हि ध्यानं। ज्ञानात् ध्यानं विशिष्यते। ज्ञानस्य महिमा नास्ति ध्यानस्य महिमा अस्ति इति न, किन्तु ध्यानात् पूर्वं तु ज्ञानस्य एव अवस्था वर्तते। यावत् कालपर्यन्तं केन प्रकारेण ध्यानं कर्तव्यम् इति ज्ञानं नास्ति चेत् ध्यानं कथं भविष्यति? अतः केचन विचारयति ज्ञानमार्गः उचितः नास्ति, ध्यानमार्गः उचितः अस्ति, किन्तु ध्यानमार्गस्य ज्ञानं तु आवश्यकम्। अतः आदौ तु ज्ञानस्य एव महिमा वर्णितः गीतः वर्तते भगवता। ज्ञानात् ध्यानं विशिष्यते, किन्तु ध्यानात् अपि श्रेष्ठं किं? ध्यानात् कर्मफलत्यागः। अत्र भगवान् कथयति कर्माणि क्रियन्ते, किन्तु कर्मणां यत् फलं प्राप्यते तस्मिन् फलेपि यदि स्पृहा न भवति, कर्मफलस्य त्यागः, तेन त्यागेन शान्तिः। अत्र शान्ति इत्यस्य एकः लक्ष्यार्थः वर्तते, तत्त्वार्थः वर्तते मोक्षः। जन्ममरणचक्रात् शान्तिः। यदा कर्मफलस्य त्यागः क्रियते तदा शान्तिः। अन्यथा शान्तिस्तु श्मशाने अस्ति, अन्यत्र नास्ति। संसारे शान्तिः नास्ति, श्मशाने शान्तिः अस्ति। अतः कदाचित् कदाचित् श्मशानस्यापि यात्रा कर्तव्या। यदा अस्माकम् अन्तिमा यात्रा भवेत् तत्पूर्वं कदाचित् श्मशानं गन्तव्यं। समानता एवं च शान्तिः इति द्वौ गुणौ श्मशाने वसतः। समानतायाः चर्चा क्रियते समाजे संसारे, यत् समानता रक्षणीया, समानता कर्तव्या, सर्वेपि जीवाः समानाः सन्ति, पक्षपातः न कर्तव्यः, एवं प्रकारेण समानता विषये बहु चर्चा भवति। किन्तु समानता कुत्र अस्ति? एवं च संसारेपि यदि मनुष्यः स्थातुम् इच्छति चेत् शान्त्या स्थातव्यं। शान्त्युपायः, शान्त्यै यत्किमपि करणीयं भवति तत् कुर्वन्तु इति चर्चा भवति।
किन्तु अनुभवेन कथयामि यद् यदि समानता कुत्रचिदस्ति, यदि शान्तिः कुत्रचिदस्ति चेत् श्मशाने अस्ति। किन्तु अत्र भगवता भगवद्गीतायां 12 अध्याये प्रोक्तं यत् त्यागात् शान्तिः। अत्र कस्य त्यागः? कर्मफलस्य। अस्माभिः कर्म क्रियते, तेन कर्मणा फलप्राप्तिर्भवति, तस्मिन् फले अस्माकं स्पृहा भवति। किन्तु परमात्मा कथयति कर्मणः यत् फलं मया दीयते तत्फलमपि यदि त्वया त्यज्यते चेत् तेन त्यागेन यत् फलं पुनः प्राप्यते तत्फलं सुमधुरम् अस्ति। तस्य फलस्य त्वया आस्वादः न गृहीतः इति कृत्वा त्वं यत् यत् कर्म करोषि तस्य कर्मणः यत् फलमस्ति तस्मिन् फले एव तव स्पृहा भवति। किन्तु कर्मणः फलत्यागस्य यत् फलमस्ति तत् फलं बहु महत्त्वपूर्णमस्ति। तेन शान्तिः वर्तते, तेन त्यागेन शान्तिः वर्तते। अतः उपनिषत्सु पुनः उक्तम् ईशावास्योपनिषदि तेन त्यक्तेन भुञ्जीथा। त्यागपूर्वकं भोक्तव्यम्, अर्थात् त्यागेन भुक्तिः। कस्य भुक्ति? तर्हि शान्त्याः, शान्तेः, मोक्षस्य, जन्ममरणचक्रादिया मुक्तिः वर्तते, तस्य आस्वादः अस्माभिः स्वीकर्तव्यः वर्तते। तत्र तद् मूलतः तत् प्रोक्तमस्ति। तेन त्यक्तेन भुञ्जेथा मा गृधः कस्यचित् धनम्। वाक्यं तु उच्चारणे बहु सरलं वर्तते, यत् त्यागपूर्वकं भोक्तव्यम्। प्रश्नः भवति त्यागपूर्वकं भोक्तव्यं नाम केन प्रकारेण, का रीतिः तत्र? तर्हि अत्र एतद् प्रोक्तं वर्तते यत् प्रारब्धकारणेन अस्माभिः शरीरं प्राप्तं वर्तते। यदि शरीरं प्राप्तं, केनचिदपि शरीरं प्राप्तं, केनापि शरीरं प्राप्तं, यत्किमपि शरीरं प्राप्तं, तत्र कारणं वर्तते प्रारब्धम्। पिपीलिकायाः शरीरमस्ति वा गजस्य अस्ति? जलचराणां शरीरं वर्तते वा स्थलचराणां? शरीरस्य कारणं प्रारब्धं, प्रारब्धस्य कारणं कर्म। अतः अत्र भगवत्पादाः प्रारब्धशब्देन यद् मूलमस्ति तत्र दृष्टिं कारयन्ति। यदत्र पश्यन्तु प्रारब्धं पुष्यति वपुः इति निश्चित्य निश्चलः। कारणं शरीरं प्राप्तं, तेन कारणेन विविधाः इच्छाः सम्प्राप्ताः। इच्छायाः कारणं किम् अस्ति? शरीरं। शरीरमस्ति इति कृत्वा इच्छा अस्ति। बाल्यावस्थानुगुणा इच्छा भवति, युवावस्थायां, प्रौढावस्थायां, वृद्धावस्थायाम् अवस्थानुगुणाः इच्छाः भवन्ति। न केवलं मनुष्यशरीरे, अन्येषु शरीरेषु अपि शरीरमस्ति इति कृत्वा इच्छा अस्ति। कपोतः अस्ति, शरीरं धृत्वा आगतः कपोतः, प्रातःकालः भवति चेत् पुनः तस्य इच्छा। पिकः भवति, पिकः मधुरं कूजति, शरीरमस्ति इति कृत्वा वक्तुं विवक्षा वर्तते, अतः सा गानं करोति वा सः कूजति, पिकः कूजति। इदानीं आम्रवृक्षस्य समयः अस्ति इति कृत्वा कोकिलानां मधुरः ध्वनिः अस्माभिः श्रूयते। कारणम् अयं समयः वर्तते तासां वा तेषां पिकानां, तासां कोकिलानां। रे रे कोकिलमा भज मौनं किंचिदुदंचय पंचमरागं नो चेत्त्वामिह को जानीते काकसमूहे पिहिते चाम्रे। तर्हि कोकिलस्य रवः, कोकिलस्य ध्वनिः, कपोतस्य उड्डयनं, तद्वद् शुकस्यापि राम राम इति कदाचित् रटनाभ्यासः। किमर्थं? तर्हि सः शुकः जानाति यत् सद्विद्या यदि का चिन्ता वराकोदरपूरणे शुकोऽप्यसनमाप्नोति राम रामेति च ब्रुवन्। शरीरं प्राप्तमस्ति इति कृत्वा एताः इच्छाः सन्ति।
यतः इच्छा नाम कदाचित् कूजनस्य, गानस्य, कदाचित् उड्डयनस्य, कदाचित् उदरपूर्तेः, एवं प्रकारेण खगयोनौ अपि विविधाः इच्छाः सन्ति। किन्तु तासां सर्वासाम् इच्छानां मूलं कारणं किमिति यदि अस्माभिः चिन्त्यते, विचार्यते चेत् एकमेव उत्तरमागमिष्यति, शरीरं। वपुः वर्धते इति वपुः, शीर्यते इति शरीरं। शरीरम् अस्ति इति कृत्वा इच्छाः सन्ति। यदि इच्छा कर्तव्या अस्ति चेत् एका इच्छा कर्तव्या, सा इच्छा का, यद् इतः परं शरीरं मास्तु। अत्र भगवत्पादैः प्रोक्तं यत् तेन कारणेन इच्छाः भवन्ति इति कृत्वा मनुष्यस्य जीवने गतिशीलता आगच्छति। गतिशीलता आगच्छति अर्थात् कर्मप्रवृत्तः भवति। शरीरमस्ति इति कृत्वा शरीरस्य लालनाय, पालनाय, वस्त्राय, भोजनाय, निवासाय, जीवनस्य चक्रं चलेत्, सम्यक् प्रकारेण चलेत्, तदर्थम् अर्थोपासनाय गतिशीलता आगच्छति। तस्याः गतिशीलतायाः अपि मूलं कारणं किं? यत् शरीरस्य इच्छाः पूरणीयाः सन्ति। अतः मनुष्यः इमां यात्रां सम्पादयति, किन्तु सा यात्रा तथा पूर्णा न भवति। किन्तु यदा यदा इच्छानिवृत्तिः भवति, पश्चात् शरीरे स्थिरता आगच्छति। चाञ्चल्यं वर्तते, किन्तु द्वयोः अस्ति, शरीरस्यापि चाञ्चल्यम् अस्ति, मनसः अपि चाञ्चल्यं वर्तते। महापुरुषाः कथयन्ति मनः भ्रमति एवं च शरीरमपि भ्रमति, अर्थात् इतस्ततः गच्छति। किन्तु यदि एकवारं शरीरं स्थिरं भवति चेत् स्थिरे शरीरे पुनः कालक्रमेण मनः अपि स्थिरं भवति। अतः ऋषयः मुनयः वने, उपवने, पर्वते, नद्यास्तटे एवं च प्राकृतिके वातावरणे कुत्रचित् एकस्मिन् स्थाने एकेन आसनेन ते स्थिराः भवन्ति। ते जानन्ति स्थिरं सुखमासनं, स्थिरं सुखमासनं। तर्हि यदा स्थिरता आगच्छति, आदौ शारीरिकी स्थिरता, पश्चात् स्थिरे शरीरे मनसः स्थिरता। यदा मनसः स्थिरता आगच्छति तदानीं शनैः शनैः इच्छानां नाशः भवति। अस्माभिः परिभ्रमणं क्रियते इति कृत्वा सर्वम् अवलोक्यते, सर्वम् अवलोक्यते इति कृत्वा इच्छा भवति, एतस्य तु एतद् एतादृशं वर्तते, एतस्य गृहम् एतादृशमस्ति, एतस्य जीवनशैली एतादृशी अस्ति, अतः मयापि एतादृशं कर्तुं किमपि करणीयं भविष्यति इति मनुष्यः विचारयति। अतः इच्छानां जन्म भवति। किन्तु एकस्मिन् स्थानेव तिष्ठति, न शरीरं भ्रमति, न मनः भ्रमति, न कुत्रचित् अस्माभिः किमपि अवलोक्यते चेत् इच्छानाम् आविर्भावः एव न भवति। इति कृत्वा ऋषयः वने उपवने उपविश्य साधनां चक्रुः। अतः तत्र इच्छायाः प्राबल्यमेव नास्ति, इच्छायाः आधिपत्यं नास्ति। सर्पाः पिबन्ति पवनं न च दुर्बलास्ते, शुष्कैस्तृणैर्वनगजा बलिनो भवन्ति, कंदैः फलैर्मुनिगणा क्षपयन्ति कालं, संतोष एव पुरुषस्य परं निधानम्। संतोषः एकः आगतः प्राप्तः चेत् पुनः स्थिरता आगच्छति। पुनश्च तितिक्षा वर्तते, जीवनस्य एका स्थिरता अस्ति। सहनं सर्वदुःखानां अप्रतिकारपूर्वकं चिन्ताविलापरहितं सा तितिक्षा निगद्यते इति भगवत्पादैः पुनः प्रोक्तं वर्तते। अतः एवं प्रकारेण यदा मनुष्यः स्थिरत्वं प्राप्नोति चेत् स्थिरतायां सत्याम् इच्छानाशः। यावत् कालपर्यन्तं स्थिरता नागच्छति तावत् कालपर्यन्तम् इच्छानाशः। अतः भवतु शरीरेणापि मनुष्यः यदि कुत्रचित् एकस्मिन् स्थाने स्थिरः भवति, केचन जनाः तादृशाः सन्ति, परिभ्रमन्ति, एकस्मिन् दिवसे अत्र भवन्ति, द्वितीयदिवसे तत्र भवन्ति,
कदाचित् व्यवसायं कुर्वन्ति चेदपि वर्षद्वयम् अत्र व्यवसायः कृतः, पुनः परिवर्तनं कृत्वा कुत्रचित् अन्यत्र व्यवसायः, एवं प्रकारेण ते अटन्ति भ्रमन्ति। तेन कारणेन किं भवति? अधिकभ्रमणेन का हानिः? तर्हि अधिकभ्रमणेन एका हानिः, यद् उत्तरोत्तरम् इच्छायाम् अभिवृद्धिर्भवति। मनुष्यः भारतदेशे परिभ्रमति, इच्छा भवति यदि इतः परं मया विदेशयात्रा कर्तव्या वर्तते। विदेशयात्रां करोति चेत् पुनः विचारयति एतावन्तः देशाः मया परिभ्रमिताः, इदानीम् अवशिष्टाः ये देशाः सन्ति तेषां देशानां मया यात्रा कर्तव्या वर्तते। पुनश्च विविधानां देशानां यात्रा क्रियते चेत् पुनः मनुष्यः विचारयति इदानीं मया चन्द्रयात्रा कर्तव्या अस्ति वा मङ्गलयात्रा कर्तव्या अस्ति। महापुरुषाः कथयन्ति मङ्गलस्य यात्रा न कर्तव्या, जीवनं मङ्गलं भवेत् तथा किमपि कर्तव्यम्। अतः शास्त्रेषु मङ्गलाचरणं प्रोक्तं। मङ्गलाचरणेन मङ्गलमस्ति, मङ्गलयात्रया मङ्गलं नास्ति। पुनश्च मङ्गलयात्रा भवति चेत् पुनः गुरुयात्रा, शुक्रयात्रा, एवं प्रकारेण श्रीमद्भागवत महापुराणे पञ्चमस्कन्धे या विविधा ग्रहगतिः गतयः प्रदर्शिताः सन्ति, निर्दिष्टाः सन्ति, ताः सर्वाः इच्छाः पुनः जागृताः भवन्ति। महापुरुषाः अपि भ्रमन्ति, किन्तु तेषां भ्रमणेन भ्रमणायाः नाशः भवति। महापुरुषाणां भ्रमणं भिन्नं, सांसारिकाणां भ्रमणं भिन्नं। तयोर्द्वयोर्मध्ये भेदः वर्तते। तर्हि एवं प्रकारेण यदि शनैः शनैः इच्छायाः ह्रासः भवति चेत् किं भवति? तर्हि तेन शरीरं क्षीणं भवति। यस्मिन् शरीरे शरीरस्य या अभिलाषा वर्तते तस्मिन् समये शरीराय तद् न दीयते चेत् शनैः शनैः क्षीणं भवति। शरीरमपि क्षीणम्, एकस्मिन् दिवसे तु भविष्यत्येव शरीरं क्षीणम्। अद्य भविष्यति वा श्वः भविष्यति, शरीरस्य स्वभावः वर्तते, अस्ति, जायते, वर्धते, विपरिणमते, एवं प्रकारेण षड्भावविकाराः शरीरस्य निर्दिष्टाः सन्ति, तत्र अपक्षीयते, विनश्यति। अद्य तु विनाशः वर्तते शरीरस्य, शिर्यते इति शरीरं। बाल्यावस्थायां शरीरं यादृशम् आसीत् तादृशम् इदानीं नास्ति, इदानीं यादृशं वर्तते तादृशं वृद्धावस्थायां न भविष्यति। तर्हि शरीरं तस्य कार्यं करोति चेत् यथा यथा शरीरं क्षीणं भवति तथा तथा इच्छाः अपि यदि क्षीणाः भवन्ति चेत् कष्टं नास्ति, समानरीत्या सहैव यात्रा भवति, शरीरेण सह इच्छाः अपि चलन्ति। किन्तु कदाचित् तादृशं भवति यद् वृद्धावस्था आगच्छति किन्तु इच्छावृद्धिर्न भवति। इच्छावृद्धिर्न भवति नाम इच्छायां वृद्धिर्भवति किन्तु इच्छा वृद्धा न भवति, इच्छा तु तरुणा एव भवति वा तरुणी एव भवति। शरीरं वृद्धम् अस्ति किन्तु इच्छा तरुणी अस्ति। तादृशम् अस्ति चेत् पुनः अग्रिमयात्रायाः अस्माभिः सज्जता क्रियते इति सर्वदा वक्तुं शक्यते। तर्हि अत्र तदुक्तं यत् इच्छासु शरीरसंलग्नासु इच्छासु प्रथमा इच्छा भवति आहारस्य। प्राप्ते काले भोजनं प्राप्स्यामि वा न प्राप्स्यामि, अद्य भोजनलाभः अस्ति वा न, शरीरं प्राप्तं, कारणं तत्तु प्रतिदिनं भवति। वैश्वानरस्तु जागृतः भवत्येव। महापुरुषाः भवन्ति ते कदाचित् न भुञ्जन्ति न खादन्ति, तथापि ते जीवन्ति, कालयापनं च कुर्वन्ति, वायुपानं कुर्वन्ति। किन्तु संसारे ये जीवाः निवसन्ति तत्र शरीरं यदस्ति तेन शरीरेण यदि प्रथमा चिन्ता काचित् भवति चेत् भोजनस्य भवति। नीतिशतकं स्मरामि, आहार निद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणां धर्मो हि तेषाम् अधिको विशेषो धर्मेण हीना पशुभिः समाना। अत्र एतस्मिन् श्लोके यः क्रमः निर्दिष्टः वर्तते सः क्रमः बहु महत्त्वपूर्णः अस्ति। प्रतिदिनं वारद्वयं वारत्रयम् आवश्यकता भवति आहारस्य। प्रतिदिनं वा प्रतिरात्रि आवश्यकता भवति एकवारं निद्रायाः, आहार निद्रा, पश्चात् भयं, पश्चात् मैथुनं। सामान्यमेतत् पशुभिर्नराणां, नराणाम् एतत् सामान्यं, पशूनाम् अपि एतत् सामान्यं, किन्तु धर्मो हि तेषाम् अधिको विशेषो। यदि एतेषु सर्वेषु अर्थात् सर्वेषु जीवेषु
प्रधानः कश्चित् विषयः दर्शितः चेत् धर्मः, कः धर्मः इति केवलं मनुष्यशरीरेण ज्ञातुं शक्नोति, अन्यथा सः ज्ञातुं न शक्नोति इति कृत्वा धर्मो हि तेषाम् अधिको विशेषो, धर्मेण हीना पशुभिः समाना। कविना उत्तमतया एतद् निर्दिष्टं। केनचित् पृष्टं कः मनुष्यः कः पशुः, तर्हि यत्र विशेषः धर्मः अस्ति सः मनुष्यः, किन्तु यस्य जीवने कोऽपि धर्मः एव नास्ति सः पशुः। तर्हि अत्रापि मनुष्यः सर्वादौ भोजनविषये चिन्तयति। पुराकाले इति कृत्वा गुरुकुलपरम्परायां तादृशी व्यवस्था आसीत् यत् छात्रैः भिक्षाटनाय गन्तव्यं, भिक्षाटनं कृत्वा आगच्छन्ति, पुनः सा भिक्षा गुरवे समर्पणीया, पश्चात् गुरुः तस्याः भिक्षायाः किमपि ददाति, स्वल्पं स्वल्पं ददाति। यदि गुरुः न ददाति कस्मैश्चित् छात्राय चेत् छात्रः विचारयति यद् अद्य मया उपवासः करणीयः वर्तते, याचना कर्तव्या नास्ति। ओ गुरो, अहं तु अवशिष्टः, भवता सर्वेभ्यः भिक्षा प्रदत्ता, मयापि भिक्षा आनीता वर्तते, सा समर्पिता अस्ति, मह्यमपि ददातु इति शिष्यः न वदति, समर्पयति। समर्प्य पुनः यदि गुरुः ददाति चेत् स्वीकर्तव्यं, नान्यथा अद्य मम उपवासः अस्ति। एवं प्रकारेण गुरुः छात्रेभ्यः तां शिक्षां प्रददाति। यदि कदाचित् कालक्रमेण भोजनमपि न प्राप्यते चेदपि तव जीवनं चलेत् इति बाल्यावस्थायां गुरुकुले स्थित्वा गुरुणा अयम् अभ्यासः कारितः भवति। अतः सा उत्तमा एका व्यवस्था कल्पिता। एवं च अस्माभिः तद्वातावरणं स्वीकृतम्, अस्माभिर्नाम भारतीयैः। इयं व्यवस्था भारतीयपरम्परायामेव वर्तते। कारणं यदि मनुष्यः एकवारं भोजनस्य चिन्तां त्यजति, पश्चात् शनैः शनैः अन्याः सर्वाः अपि चिन्ताः, अन्याः सर्वाः अपि इच्छाः शनैः शनैः क्षीणाः भविष्यन्ति। सर्वादौ प्रथमा चिन्ता भवति भोजनस्य, भोजनाच्छादने चिन्ता वा चिन्तां वृथा कुर्वन्ति वैष्णवाः, यो हि विश्वम्भरो देवः स भक्तान् किमुपेक्षते। तत्रापि उक्तं यत् प्रथमा चिन्ता भवति भोजनस्य। बालः शिशुः मातुः गर्भात् यदा जन्म प्राप्नोति तस्मिन् समये सर्वप्रथमं कार्यं किं करोति? स्तनपानं। भोजनेन अस्माकं जीवनस्य प्रारम्भः अस्ति। भवतु मातुः दुग्धं, किन्तु तद् भोजनं, तेन भोजनेन अस्माकं जीवनस्य प्रारम्भः इति कृत्वा जीवने सर्वाधिका चिन्ता भवति भोजनस्य। यद् मम भोजनस्य किं, मध्याह्नकाले भोजनं प्राप्स्यामि इति तु मम गृहे व्यवस्था वर्तते, किन्तु सायन्तनस्य भोजनस्य किं, द्वितीयदिवसस्य भोजनं किम् इति कृत्वा वयं भारतीयाः किं कुर्मः? षाण्मासिकम् अन्नम् अस्माकं गृहे भवतु, तादृशीं व्यवस्थां वयं कुर्मः। गोधूमाः, तैलं, तत्सर्वं षण्मासात्मकं वर्षात्मकम् अस्माभिः प्रपूर्य स्थाप्यते। किमर्थं? भोजनस्य चिन्ता अस्ति इति कृत्वा। एतस्य वर्षस्य गोधूमाः उत्तमाः आगताः सन्ति, स्वीकुर्वन्तु, स्थापयन्तु। तैलस्य पात्राणि, तैलं समग्रस्य वर्षस्य, तद्वत् अन्येपि रसशालायाः ये पदार्थाः सन्ति ते प्रायः पदार्थाः अस्माभिः प्रपूर्यन्ते। भोजनस्य चिन्ता अस्ति इति कृत्वा। अतः प्रथमा चिन्ता वर्तते भोजनस्य। अतः भगवत्पादैः प्रोक्तं यत् अत्र भगवत्पादैः प्रोक्तं नाम अनेन विषयेण तत् स्पष्टं भवति यत् प्रथमा यदि चिन्ता त्याज्या वर्तते चेत् भोजनस्य चिन्ता त्याज्या। मध्याह्नकाले भोजनस्य किं भविष्यति इति चिन्ता न कर्तव्या। परमात्मना अयं देहः प्रदत्तः वर्तते, अद्य मम प्रारब्धे भोजनमस्ति चेत् यस्मात् कस्मात् स्थानादपि आगमिष्यति। पिपीलिका व्यवसायं कर्तुं न गच्छति, पक्षिणः खगाः उद्योगं कर्तुं न गच्छन्ति, तथापि ते भोजनं तु प्राप्नुवन्ति। किमर्थं? यो हि विश्वम्भरो देवः, स विश्वम्भरः अस्ति, विभुः अस्ति चेत् सर्वेषां पालनं पोषणं रक्षणं कर्तुं तस्य दायित्वं वर्तते। जलाशये ये जीवाः सन्ति तेपि भोजनं प्राप्नुवन्ति चेत् अहं न प्राप्स्यामि? प्राप्स्याम्येव यदि अस्ति मम प्रारब्धेन, अन्यथा उपवासः, व्रतं।
का हानिः भविष्यति? एकवारं कदाचित् भोजनं न प्राप्यते चेत् का हानिः? अस्माभिः न शैथिल्यम् आगच्छति, मम मस्तिष्कं परिभ्रमति, किं भविष्यति इतः परम्? एवं प्रकारेण सः विचारयति। किन्तु अत्र भगवत्पादैः इदं साक्षात् प्रोक्तं यत् प्रारब्धस्य कारणं वर्तते शरीरं, शरीरस्य कारणमस्ति प्रारब्धं। तर्हि अत्र अस्माभिः एतस्मिन् विषये चिन्ता न कर्तव्या, चर्चापि न कर्तव्या, चिन्तनं कर्तव्यं चेत् ज्ञानमार्गस्य। धैर्यं धृत्वा इति निश्चित्य निश्चलः इति उक्तं। तर्हि यदि शरीरं भोजनं न प्राप्नोति चेत् वयं चिन्तिताः भवामः। एवं च तस्याः चिन्तायाः प्रभावः पुनः शरीरे पतति। प्राकृतिकनियमः, अयं प्राकृतिकः एकः नियमः वर्तते। भोजनं न प्राप्यते, चिन्ता भवति, चिन्ता भवति, तस्य प्रभावः पुनः शरीरे भवति। यः कोऽपि मनुष्यः चिन्तायां भवति शरीरेण ज्ञातुं शक्यते। तस्य मुखं दृष्ट्वा, नेत्रे दृष्ट्वा ज्ञानं भवति यदयं चिन्तायाम् अस्ति। न केवलं भोजनस्य चिन्ता भवति, किन्तु यदा भोजनस्य चिन्तानिवृत्तिः भवति, भोजनात् चिन्ता नास्ति वा भोजनस्य चिन्ता नास्ति चेत् पुनः अग्रिमा या चिन्ता वर्तते तस्याः चिन्तायाः प्रभावः मनुष्यस्य शरीरे जीवने अस्माभिः द्रष्टुं शक्यते। चिन्ता चिता समा नास्ति बिन्दुमात्र विशेषतः। सजीवं दहते चिन्ता, निर्जीवं दहते चिता। द्वयोर्मध्ये भेदः, किन्तु बिन्दुमात्र विशेषतः। एका चिन्ता वर्तते, एका चिता अस्ति। चिन्तया सजीवं दहते चिन्ता। यावत् कालपर्यन्तं शरीरे जीवः अस्ति तावत् कालपर्यन्तं चिन्तया सह दग्धः भवति जीवः। निर्जीवं दहते चिता। तर्हि एवं प्रकारेण मनुष्यः यदि साहसं करोति, यथा पक्षिणः, पशवः, अन्ये प्राणिनः स्व उदरपूर्त्यै चिन्तां न कुर्वन्ति, तद्वद् मयापि चिन्ता न कर्तव्या स्व उदरपूर्त्यै। नान्यथा उदरं भरिणो जीवा वराः काकूटभाषिणः इति श्रीमद्भागवत महापुराणे माहात्म्ये प्रोक्तमस्ति। तर्हि अत्र भोजनस्य एवं प्रकारेण एवं विधा चिन्ता नास्ति। तर्हि प्रारब्धं पुष्यति वपुरिति निश्चित्य निश्चलः धैर्यमालम्ब्य यत्नेन। अत्र यत्नः कर्तव्यः धैर्यं प्राप्तुं। पुनश्च स्वाध्यासापनयं कुरु इति स्वतः अग्रिमं तु सिद्धं भविष्यति। अस्तु, कालः सञ्जातः इति कृत्वा द्वाभ्यां श्लोकाभ्यां सत्रमिदं भगवच्चरणौ समर्प्य अत्र अस्माभिः पूर्णं क्रियते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।